अस्य श्री चन्द्रकवचस्तोत्रमहामन्त्रस्य गौतमऋषिः गायत्रीछन्दः सौमो देवता रम्बीजं संसक्तिः। ॐ कीलकं मम सोमग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः। वां अङ्गुष्ठाभ्यां नमः, वीं तर्जनीभ्यां नमः, ॐ मध्यमाभ्यां नमः, वैं अनामिकाभ्यां नमः, वं कनिष्ठिकाभ्यां नमः, वः करतलकरपृष्ठाभ्यां नमः। एवं हृदयादिन्यासः। भूर्भुवस्सुरोमिति दिग्बन्धः। ध्यानं सोमं द्विभुजपद्मं च शुक्लाम्बरधरं शुभं श्वेतगन्धानुलेपं च मुक्ताभरणभूषणं श्वेतास्वराधमारूढं मेरुं चैव प्रदक्षिणं सोमं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वायुदेवस्य नयनं शङ्करस्य च भूषणम्। एवं ध्यात्वा जपेन्नित्यं चन्द्रस्य कवचं मुदा शशी पातु शिरोदेशे फालं पातु कलानिधिः चक्षुषी चन्द्रमाः पातु श्रुति पातु कलात्मकः घ्राणं पक्षकरः पातु मुखं कुमुदबान्धवः सोमः करौतु मे पातु स्कन्दौ पातु सुधात्मकः ऊरु मैत्रीनिधिः पातु मध्यं पातु निशाकरः कटिं सुधाकरः पातु पुरः पातु ससंधरः मृगाग्नो जानुनी पातु जङ्घे पात्वमृताब्धिजः पादौ हि मकरः पातु चन्द्रोऽखिलं वपुः। एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत् इति श्री ब्रह्मवैवर्ते महापुराणे दक्षिणखण्डे चन्द्रकवचं सम्पूर्णम्।